జ్యోత్స్న మరియు సావిత్రిబాయి పూలే అవార్డ్ గ్రహీత, హెడ్ ఆఫ్ పురాణ ఇతిహాస డిపార్ట్మెంట్ ఆఫ్ నేషనల్ సాంస్క్రిట్ యూనివర్సిటీ తిరుపతి, మెంబర్ ఆఫ్ ఎన్ఈపి సిలబస్ కమిటీ శ్రీమతి పరిమిత పాండే గారిని ప్రిన్సిపల్స్ ఆఫ్ గుడ్ గవర్నెన్స్ ఇన్ ద రామాయణ విత్ రిఫరెన్స్ టు ద ఇండియన్ కాన్స్టిట్యూషన్ గురించి దిశానిర్దేశం చేయవలసిందిగా కోరుతున్నాం. సర్వేభ్యః నమస్కారాः. రామాయ రామచంద్రాయ రామభద్రాయ వేధసే రఘునాథాయ నాథాయ సీతయా పతయే నమః. తత్ర అహం సంస్కృతేన వదామి ఇతి ధన్యవాదాः. తత్ర విషయः భవతి ప్రిన్సిపల్స్ ఆఫ్ గుడ్ గవర్నెన్స్ ఇన్ రామాయణ విత్ రెఫరెన్స్ టు ద ఇండియన్ కాన్స్టిట్యూషన్. आदौ अवसरेस्मिन् तत्र रामनारायण संस्थायाः अध्यक्षाः नागेश्वरराव महाभागाः तेषां कृते अहं मम प्रणमाञ्जलिं विनिवेदयामि. अत्र उपस्थिताः सन्ति अस्माकं गुरवः ये भवन्ति अस्याः संस्थायाः निर्देशकाः लजपतिराय महाभागाः. तेभ्यः महाभागेभ्यः अहं मम प्रणमाञ्जलिं विनिवेदयामि. उपस्थिताः सन्ति विजय राघवाचार्युलु महोदयाः, लक्ष्मीनारायण महोदयाः एवं तत्र तेषां कृते अपि अहं मम कार्तज्ञं प्रणमाञ्जलिं च विनिवेदयामि. उपस्थिताः सन्ति अत्र बहवः न्यायविशारदाः. तत्र रामायणम् अनुसृत्य तेषां तत्र कथम् अस्ति, न्यायेन मार्गेण कथं तत्र रामायणस्य रक्षा भवितुम् अर्हति, स्वीयविचारैः तत्र ते उपस्थापितवन्तः. तेभ्यः सर्वेभ्यः अहं तत्र मत्पक्षतः तथा संस्थायाः पक्षतः अहं मम कार्तज्ञं विनिवेदयामि. वयं सर्वे जानीमः तत्र रामायणं भवति अस्माकम् आदर्शग्रन्थः इति. रामायणं विना जीवनं नास्ति. रामायण तत्र रामः भवति मर्यादा पुरुषोत्तमः. रामः भवति तत्र तदर्थम् उच्यते रामो विग्रहवान् धर्मः. तत्र धर्मस्य विषये भवन्तः सर्वे बहुधा उक्तम्. अस्माकं संविधाने सुशासनव्यवस्थायां तत्र रामायणस्य महत्त्वपूर्णं योगदानमस्ति. तत्र यथा इदानीं वयं सर्वे अस्माकं भारतवर्षस्य प्रधानमन्त्रिणां निर्देशः यत् वर्तते विकसित भारत इति, तदर्थं तत्र नेशनल् एजुकेशन् पालिसि अपि इदानीम् अस्माकं समग्र भारतवर्षे प्रत्येकेषु विश्वविद्यालयेषु तत्र परिचालितम् अस्ति. तत्र इंटर्डिसिप्लिनरी कोर्स माध्यमेन वयमपि रामायणं स्वीकर्तुं शक्नुमः इति अस्माकं ये भवन्ति वरिष्ठाः तत्र अध्यक्षाः निर्देशकाः तेषां तत्र इदानीं तत्र सततचेष्टा वर्तते. ते तत्र प्रयासरताः भवन्ति कथं समत्वं सर्वत्र भवितुम् अर्हति. रामायणस्य चेत् तत्र रामायणे यथा वाल्मीकिमहर्षिणा उक्तं तत्र रामो राज्यम् उपासित धर्मेण पृथिवीमिमां चकार सत्यसन्धश्च प्रजाः धर्मेण चारयत्. यदा रामायणकाले तत्र सर्वे तत्र सत्मार्गेण आसन्, धर्मस्य अवलम्बनं कृत्वा स्वीयजीवनं तत्र परिचालनं कृतवन्तः. तथैव इदानीम् इयं संस्थायाः तदेव लक्ष्यं भवति. तत्र ये तत्र विचारकाः आसन् स्वीयविचारेण अपि उपस्थापितवन्तः. कथं तत्र अपेक्षते, इक्वालिटी अपेक्षते, जस्टिस् अपेक्षते, लिबर्टी अपेक्षते, फ्याटर्निटी अपेक्षते एवं तत्र तेन सह वेल्फेर् जनमङ्गल प्रत्येकस्मिन् क्षेत्रे यदि वयं समतायाः अवलम्बनं कुर्मः तर्हि अवश्यम् अस्माकं स्वप्नं यत् अस्ति रामराज्यं तत् सार्थकं भविष्यति. अत्र नास्ति सन्देहः. तत्र रामराज्ये तत्र केवलं धर्मस्य परिपालनं न आसीत्, तत्र समतायाः अपि आसीत्, समदर्शिता आसीत् मुख्यलक्ष्यं श्रीरामचन्द्रस्य राजत्वसमये. पुनः तत्र भवतु नाम तत्र प्रजानाम् अत्र बहवः अपि उक्तवन्तः न्यायाधीशाः स्वीयभाषणे कथं तत्र किम् आदर्शपुत्रः रामः आसीत्. न केवलम् आदर्शपुत्रः, तत्र विमातृः वाक्यं श्रुत्वापि
कदापि तत्र स्वीय स्थिरत्वं सः प्रतिपादितवान् तदानीं तदेव स्थिरः भवति रामचन्द्रः। तत् स्थिरत्वं धैर्यशीलता अस्माकं सर्वेषाम् अपेक्षते प्रत्येकस्मिन् क्षणे यथा आसीत् अस्माकं तत्र रामायणकाले। रामायणस्य मुख्यलक्ष्यं भवति अस्माकं तत्र सर्वदा वयं यत् रामराज्यस्य यत् लक्ष्यं भवति तत्र जस्टिस् विषये अपि तत्र अस्माकम् अयोध्याकाण्डे उक्तं वर्तते। गमिष्यामि अहमपि अद्य वनं सत्यपराक्रमः भारताय प्रजाः सर्वदास्ये स च मम प्रियः। भरतः मम भ्राता। इदानीं मम प्राक् एव तत्र उक्तवन्तः एक न्यायाधीशाः ते उक्तवन्तः तत्र इदानीं गृहे गृहे केसेस् प्रचलन्ति इति। तर्हि कथं तत्र राजा रामचन्द्रस्य आसीत् विचारः, अहं गच्छामि चिन्ता नास्ति, मम कृते चिन्तनं मास्तु, तत्र भरतः मम भ्राता। तर्हि भातृत्वस्य भातृभावनायाः अस्माकं भारतीयसंस्कृतेः भवति मूलस्तम्भं। यदि वयं चिन्तयामः तत्र सः मम भ्राता, तत्र किम् अस्ति, अवश्यं तत्र सः भ्रातृत्वभावनायाः कथं तत्र आसीत् रामायणकाले रामचन्द्रस्य आचरणात् वयं ज्ञातुं शक्नुमः। तदपि तत्र विचारत्वेन अपि वयं ग्रहणं कर्तुं शक्नुमः। पुनः अपि उक्तम् अयोध्याकाण्डे, नाहं जीवामि नार्येय वचनेन असितक्षणे गमिष्यामि अरविन्दाक्ष्य वनमेव सह अनुजः। तत्र अनुजेन सह हे अरविन्दाक्ष्य भरतः अपि वदति, हे अरविन्दाक्ष्य, हे कमलनयनः, हे रामचन्द्रः मम भवन्तः भवन्ति मम ज्येष्ठभ्राता। अहमपि अत्र राज्यशासनं कर्तुं न इच्छामि, अहमपि तत्र गमिष्यामि वनम् अनुजे तत्र यत्र भवन्तः भवन्ति तत्रापि अहं तिष्ठामि इति सः अपि वदति। तर्हि अत्र भ्रातृत्वभावस्य कथम् अस्ति इतः वयं ज्ञातुं शक्नुमः। भारतीयसंविधानस्य तत्र एकं आर्टिकल् 14 तत्र the reflects of a constitutional principle of equality before law. Article 14 तत्र even the king is not above the law. राजा अपि तत्र नियमानुगुणं स्वीय तत्र नियमस्य परिपालनं कर्तुं शक्नोति वा उल्लङ्घनमपि कर्तुं शक्नोति यदि प्रजा इच्छन्ति। तर्हि तत्र परिपालने अपि लिबर्टि स्वतन्त्रता अपि तत्र आसीत् रामराज्ये। सकृतेव प्रपन्नाय तवास्मीति यजाचते अभयं सर्वभूतेभ्यः ददामि एतत् व्रतं मम। सर्वभूतेषु श्रीरामचन्द्रः वर्तते। तत्र कथं यदि भगवान् रूपेण यदि वयम् अवतारत्वेन भगवान् तत्र श्रीरामचन्द्रं स्वीकुर्मः तर्हि तेषां तत्र मानव ते कुत्रापि न दर्शितवन्तः तत्र मम अवतारः तत्र अस्मिन् काले त्रेतयाम् अहम् अवतारत्वेन तिष्ठामि इति। तदर्थमेव अहं मानवानां कृते यत्किमपि करोमि तत्र मानवत्वेन एव करोमि, मानवानां कृते एव मम समर्पणं भवति। अनन्तरं ये जनाः अत्र तिष्ठन्ति ते अवगन्तुं शक्नोति सः रामचन्द्रः कथं राजा आसीत्, प्रजापालने तस्य कर्तव्यं कथम् आसीत्। तदर्थं तत्र अत्रापि एवं प्रकारेण उक्तमस्ति कान्स्टिट्यूशन् लिबर्टी ऑफ थॉट फेथ एंड वर्शिप। एतदपि अस्माकं प्रियम्बल मध्ये अपि उक्तं वर्तते। आल्सो रेस्पेक्टेड to autonomy of allies. He gave Surgiva the liberty to rule Kiskinda instead of interfering. Tatra Sugrivasya Krutepi Tahi Dattam Sugrivamevu tu tada rajanam vanavasinam Chakara Ramaha Satyatma Dharmena cha Jasasvina. Tatra Bhavantaha Idanim Tatra Balehe Badha Sanjataha Balihi Mrutuvaranam Krutavan Bhavantaha Itaha Param Samyakataya Kiskinda राज्य शासनं तत्र कुर्वन्तु परन्तु कथम अत्रापि न्यायमार्गेण भवन्तः कुर्वन्तु इति किष्किन्धाकाण्डे उक्तं वर्तते। तर्हि एवं प्रकारेण तत्र
एवं प्रकारेण अपि समतायाः विषये उक्तम् अस्ति। इदानीम् अस्माकं संविधानमपि यथा समता ममता जनता इति मन्त्रत्रयेण सर्वे भवन्तु इति तत्र सर्वत्र उक्तं वर्तते। तथैव प्रत्युत्थाय महातेजः शबरी भक्तिपूर्वकं पूजयामास धर्मात्मा प्रत्यवंशं देवतामिव। तत्र सा शबरी बहुदिनात् अपेक्षारतः आसीत्, कदा मम रामः आगच्छति। तत्र सः न तस्याः चिन्तनं न आसीत् अयं रामः देवता वा कः एषः मानवः वा देवः वा एषः कः, तथापि सा अचिन्तयत्। किम् अचिन्तयत्? एषः रामः एकस्मिन् दिवसे मम कुटीरं प्रति अवश्यम् आगच्छति। तदर्थं सः अत्र इक्वालिटी वयं द्रष्टुं शक्नुमः, समतायाः भावः वयं द्रष्टुं शक्नुमः। अस्माकम् अनुभवः प्रत्येकेषु क्षेत्रेषु जाति वर्ण निर्विशेषेषु वयं सर्वे समानाः। अयं भावः अस्मासु यदि भविष्यति तर्हि तत्र रामराज्यस्य स्वप्न यत् अस्ति अस्माकं सर्वेषां मनसि तत् अवश्यं सफलं भविष्यति, अत्र नास्ति सन्देहः। पुनः तत्रापि फ्रेटर्निटी अर्थात मैत्रीभावः, सर्वेषु एका भावना भवेत्। सः मम भ्राता सा मम भगिनी। तदर्थं तत्र रामो अनुजं च भरतं शत्रुघ्नं चापि लाघवं बभूव प्रियः सर्वेषां यथा चात्मा तथा परः इति अयोध्याकाण्डे उक्तं वर्तते। तत्र तथैव तर्हि अयं भावः सर्वेषु भवेत् इति वाल्मीकिना उक्तं रामायणग्रन्थे। तथैव तत्र वेल्फेर् जनमङ्गलविषये अपि उल्लिखितम् अस्ति। न शोकं न व्याधिं किञ्चित् न दुःखं न च दारिद्र्यं न चापि अन्यतन्यम् उद्वेगं न राज्ञम् अपि चापि वै। तर्हि रामराज्ये दुःखं न आसीत्, शोकः न आसीत्। तत्र किञ्चित् दुःखः कुत्रापि भवति चेत् झटति लाघवं कथं भवति इति सर्वे तत्पराः आसन्। सर्वेषु तथा समता आसीत्, समभावपन्नाः सर्वे आसन्। अस्माकं तत्र किं पार्ट् V संविधाननियम तत्रापि उल्लिखितम् अस्ति। तत्र रामराज्ये एवं अपि उत्तराखण्डे लिखितम् अस्ति, नारीणां दूषणं किञ्चित् न प्रजानाम् अपि स्मृतं न च व्याधिजनं व्याधिं न च व्यापादनम् अश्नुते। तदानीं तत्र नारीणां दूषणम् अपि न आसीत्। एवं प्रकारेण तत्र मया अत्र प्रिन्सिपल् रूपेण यत् अस्ति अस्माकं सुशासनव्यवस्थाः भारतीयसंविधानस्य रामायण अनुसारं मया अत्र लिखितम्। आङ्ग्लभाषायां लिखितं, परन्तु संस्कृतभाषायां मया उक्तं। तत्र अमुम् अवसरकल्पितवतेभ्यः रामनारायणसंस्थायाः अध्यक्षेभ्यः तत्र नागेश्वरराव महोदयेभ्यः उपस्थितेभ्यः मम गुरुभ्यः तत्र निर्देशकेभ्यः लाल लजपत राय महाभागेभ्यः सर्वे तत्र ज्येष्ठेभ्यः अस्माकं चक्रधर साक्षात् हनुमत् सदृशाः भवन्ति चक्रधर महाभागाः तत्र परमभक्ताः विगतवर्षेभ्यः आरभ्य अहं तत्र तान् पश्यामि तथैव भवन्ति सर्वान् तत्र समतायाः तत्र उदाहरणत्वं वयं तत्र द्रष्टुं शक्नुमः। अस्माकं दीप्तिमहाभागाः अत्र संयोजिकाः वर्तन्ते, ताभ्यः महाभागेभ्यः अपि अवसरेऽस्मिन् अहं धन्यवादान् विज्ञापयामि। अस्माकं तत्र गौरीनित्यामहाभागाः ताभ्यः महाभागेभ्यः अपि अहं मत्पक्षतः धन्यवादान् वितनोमि। उपस्थितेभ्यः सर्वेभ्यः रामनारायण परिवारेभ्यः सर्वेभ्यः मम कार्तज्ञ धन्यवादान् च वितीर्य विरमामि विस्तरात्। जय श्री राम। It's really not easy to deliver a speech in Sanskrit with so much confidence. Let us give a big applause to her. Yeah. So Dr. Parimita Panda గారిని సత్కరించవలసిందిగా నీరజవల్లి గారిని నారాయణం నీరజవల్లి గారిని కోరుతున్నాం.